नमः सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। वृद्धिरादैच अदेङ्गुणः इको गुणवृद्धि न धातुलोप आर्धधातुके ङिति च दीर्घीवे वीटां हलोऽनन्तराः संयोगः मुखनासिकावचनोऽनुनासिकः तुल्यास्य प्रयत्नं सवर्णं नाज्झलौ ईदूदे द्विवचनं प्रगृह्यम् अदसोमात् शे निपात एका जनाङ् ओत् संबुद्धौ शाकल्यस्येतावनार्षे उन्यः ऊ ईदूतौ च सप्तम्यर्थे दाधाघ्वदाप् आद्यन्तवदेकस्मिन्। अत्सन्धिप्रकरणस्य अन्तिमः भागः अस्माभिः अध्येतव्यः अस्ति, प्रकृतिभावः इति। एतावता वयम् अत्सन्धिप्रकरणे सप्त सन्धयः ये मुख्याः सन्ति तेषां सूत्राणि उदाहरणानि च अधीतवन्तः। गतवर्गे गोशब्दस्य विशिष्य यत्र सूत्राणि विद्यन्ते तदपि कुत्र अपदान्ते वा एङ्गन्तत्व अभावे वा विशेषः कोऽपि नास्ति। सामान्यं यण् सन्धिः एङ्गन्तत्वं नास्ति चेत् कः अर्थः? ह्रस्वः अस्ति, ह्रस्वे कृते उकारः अस्ति, उकारस्य अचिपरे यण् भवति। सवर्णः अस्ति चेत् सवर्णदीर्घः भवति। ओकारः उकारो वा अस्ति चेत् एचो यवायावः इत्यनेन अयादिसन्धिः सामान्यः भवति। किन्तु यदा समासे गोशब्दः विद्यते, प्रातिपदिकरूपेण तिष्ठति, तत्र एङन्तत्वं भवति, पदान्तत्वं भवति। तत्र अचिपरे केचन विशेषनियमाः उच्यन्ते। इन्द्रशब्दः अस्ति चेत् तत्र इन्द्रे च इति सूत्रेण नित्यम् अवङ् इति आदेशः विधीयते। अयमादेशः ङित् अस्ति, अतः ङिच् इत्यनेन अन्त्यादेशः। गोशब्दे अन्त्यः ओकारः, तस्य अव इति अकारान्तः आदेशः भवति। गव इन्द्रः, आद्गुणः इत्यनेन गुणे कृते गवेन्द्रः इति रूपं भवति। इदं सूत्रम् एतदेकमेव रूपं लक्ष्यीकृत्य निष्पन्नम् अस्ति। गोशब्दः इन्द्रशब्दः उभयमपि फिक्स्ड् एव, तत्र अन्यत् किमपि उदाहरणं भवितुं नार्हति इन्द्रे च इत्यस्य। अपरं सूत्रमस्ति, वस्तुतः सूत्रद्वयमस्ति, ह्रस्व अकारे परे। अति एङः पदान्तादति इत्यतः अति इति अनुवर्त्य सर्वत्र विभाषा गोः इति सूत्रेण प्रकृतिभावः विकल्पेन विधीयते। अर्थात् ह्रस्व अकारे परे सन्धिरेव न भवति इत्यर्थः। तदा गो अग्रं, गो अधिपः इत्यादि रूपाणि सिद्ध्यन्ति। अन्यदपि सूत्रमस्ति अवङ् स्फोटायनस्य इति। तत्र अचि परे सर्वेषु अज्वर्णेषु परेषु अवङ् इति आदेशः विधीयते। ह्रस्वाकारः अपि अजेव, अतः अवङादेशः अपि विकल्पेन भवति। गव अग्रं सवर्णदीर्घे कृते गवाग्रम् इति। उभयोः अभावे अवङादेशः विकल्पः, प्रकृतिभावः अपि विकल्पेन, उभयोः अभावे सामान्यः सन्धिः एङः पदान्तादति इति पूर्वरूपं भवति। एवञ्च रूपत्रयम् अत्र सम्भवति, यत्र समासे गोशब्दः पूर्वपदमस्ति, अग्रे ह्रस्व अकारः अस्ति। तत्र अन्यः स्वरः अस्ति चेत् उत्तरपदे ह्रस्व अकारं विहाय अन्यः कश्चित् स्वरः अस्ति चेत् प्रकृतिभावः न भवति। अवङ्स्फोटायनस्य इत्यनेन अवङादेशः भवति। तस्य अभावे
एचोयवायावः इत्यनेन अवादेशः भवति। ओकारस्य अव् इति अवादेशे कृते लोपशाकल्यस्य इत्यनेन वलोपस्य प्रसक्तिः अस्ति। यद्यपि प्रयोगेषु प्रायः न दृश्यते। एतादृशरूपद्वयं प्रयोगे दृश्यते किन्तु तदपि भवितुम् अर्हति। As I said, a theoretical possibility ग ईशः इति भवितुम् अर्हति। इदानीं वस्तुतः प्रकृतिभाव प्रकरणं वयं प्रविशामः। प्रकृतिभावस्य त्रीणि सूत्राणि अस्माभिः अधीयन्ते। तत्र प्रथमं सूत्रम् अस्ति प्लुत प्रगृह्या अचिनित्यम् इति। प्लुतस्य प्रगृह्यस्य च प्रकृतिभावः भवति इति उच्यते। प्लुतः नाम कः, प्रगृह्यः नाम कः, कुत्र भवति इति अस्माभिः ज्ञातव्यम् अस्ति। प्लुतसंज्ञा अपि अस्ति, प्रगृह्यः इत्यपि संज्ञा। कुत्र भवति इति जानीमः चेत् कुत्र प्रकृतिभावः इत्यपि ज्ञातुं शक्नुमः। अतः अस्मिन् खण्डे प्लुतः तस्य प्रकृतिभावः इत्येतदंशं वयं पश्यामः। आदौ प्लुतः। प्लुतस्य किं संज्ञासूत्रं तु वयं जानीमः। ऊकालो झ्रस्वदीर्घप्लुतः इत्यनेन उश्च ऊश्च ऊश्चवः वाम कालः इव कालः यस्य सः अच क्रमात् ह्रस्व दीर्घ प्लुतसंज्ञः स्यात् इति प्लुतसंज्ञा विहिता। कस्य स्वरस्य प्लुतसंज्ञा भवति? यस्य ऊ इति उच्चारणकालेन समकालः भवति। ऊ इति उच्चारणं कर्तुं यावान् कालः अपेक्ष्यते तावान् कालः यस्य स्वरस्य भवति सः प्लुतस्वरः इति तेन सूत्रेण उच्यते। तदेव अस्माभिः त्रिमात्रस्तु प्लुतो ज्ञेयः, त्रैमात्रिकः वर्णः प्लुतः इत्युच्यते। तत्तु ज्ञातं, प्लुतः नाम कः इति ज्ञातं, किन्तु कुत्र भवति प्लुतस्वरः? यथा ह्रस्वस्वरः दीर्घस्वरश्च भाषायां स्वभावेनैव सिद्ध्यति। अर्थात् इदानीं यत् अस्ति तत्र ह्रस्वाकारः अस्ति, पश्यामः चेत् तत्र दीर्घः अकारः अस्ति। ह्रस्वः दीर्घः उभयोः अपि भाषायां स्वयं सिद्धत्वम् अपि अस्ति। कदाचित् तु यथा रम इति धातुः अस्ति तत्र ह्रस्व अकारः अस्ति, तत्र राम इति यदा कुर्मः ह्रस्वस्य अकारस्यैव दीर्घः भवति इति सत्यं। सो कदाचित् ह्रस्वस्वरः दीर्घत्वेन परिवर्तते, कदाचित् दीर्घस्वरः ह्रस्वत्वेन परिवर्तते। एवं परस्परं परिवर्तनं तु अस्ति, किन्तु स्वयं सिद्धत्वेन अपि ह्रस्वः दीर्घः इति उभयमपि भाषायाम् अस्ति. So when we dig Vyakarana and keep going back to the root, so a verb root is like the basic vocabulary for Sanskrit. From verbs most of the other words are generated, but in the verb itself we have both hrasva and dirgha. So patha, it is originally hrasva akara. It has not evolved from something else. Similarly, in a dhatu like khad, dirghaha akaraha asti. Kintu plutaswaraha evam swayam kutrapi na vidyate. Sarvada प्लुतस्वरस्य निष्पत्तिः ह्रस्वाद्वा दीर्घाद्वा भवत्येव. So plutas are not originally occurring in in those underived particles or words, but it is always derived using a specific set of sutras. Atayeva pluta vidhayakani sutrani ashtadhyayam santi. तेषु तेषु प्रसंगेषु एव प्लुतस्य विधानं भवति. So a plutaswara always would have been either a hrasva or a dirgha, which is being converted to a pluta because of certain nimittas. Iti prathamaha amshaha.
द्वितीयः अंशः सर्वः प्लुतः विकल्प्यते इति सिद्धान्तः अस्ति। तत्र किं कारणं कथं ज्ञायते इत्यादि लघुकौमुद्यां तस्य विचारः नास्ति, सिद्धान्तकौमुद्याम् अस्ति, किन्तु सर्वः प्लुतः विकल्पेन भवति। प्लुतः करणीयः एव इति नास्ति, विकल्पेन प्लुतः भवति इति सामान्यतः अंशद्वयं प्लुतस्य विषये। तत्र अष्टमाध्याये द्वितीयपादे तत्र वाक्यस्य टेः प्लुतः उदात्तः इति सूत्रमस्ति। तस्मिन् अधिकारे इदम् अधिकारसूत्रमस्ति। अस्मिन् अधिकारे प्लुतस्वराणां विधानं कृतमस्ति। तत्र पुनः बहूनि प्लुतविधायकानि सूत्राणि वेदप्रयोगसम्बद्धानि सन्ति। वेदेषु बहुत्र प्लुतस्वरस्य प्रयोगः श्रूयते। भाषायां प्लुतस्वरस्य प्रयोगः न्यूनः एव, तथा विरलः एव, बहुधा श्रूयते इति न। विशिष्य इदमेकमेव सूत्रं लघुसिद्धान्तकौमुद्यां बोध्यते। तदेव लौकिकभाषायां प्लुतस्य प्रयोगः इति चेत् अनेनैव भवति। प्रायेण अन्यविधस्य प्लुतस्य प्रयोगः विरलः। अतः एकमेव सूत्रम् अत्र दत्तमस्ति, किन्तु अन्यानि अपि सूत्राणि सन्ति। यदि वयं तत्र अष्टाध्यायीं पश्यामः, तत्र वाक्यस्य टेः प्लुत उदात्तः इति अधिकारे प्लुतस्वराणां विधानं क्रियते। अतः कुत्र कुत्र प्लुतः भवति इति ज्ञातव्यं चेत् अयम् अधिकारः द्रष्टव्यः। अष्टमाध्याये द्वितीयपादे वाक्यस्य टेः प्लुत उदात्तः इत्यस्ति। सो 82 द्व्यशीतितमम् इदं सूत्रम् इत आरभ्य अष्टोत्तरशततमसूत्रपर्यन्तम्. So till the end of the pada, I think. So starting from here, so 8 to 108, till the end of the pada you have the adhikara. So there are about prayaha पञ्चविंशतिः अथवा षड्विंशतिः सूत्राणि सन्ति प्लुतसम्बद्धानि। एतेषु सर्वेषु प्लुतस्य विधानं क्रियते। किन्तु लघुसिद्धान्तकौमुद्याम् एकमेव सूत्रम् अस्माभिः इदानीं विमृश्यते, दूराद्धूते च इति। दूरात् हूते इति छेदः, पदस्य छेदः तु दूरात् हूते। वयम् अग्रे अग्रिम अध्याये हल् सन्धि विषये वयं जानीमः। अत्र पूर्वसवर्णसन्धिः इत्यस्ति। तद् हितं तद्धितम् इति यथा हकारस्य स्थाने धकारादेशः भवति, एवम् अत्रापि दूराद् हूते इति स्थिते हकारस्य स्थाने धकारादेशः भवति, दूराद्धूते इति भवति। सो दूरात् हूते वाक्यस्य टेः प्लुतः उदात्तः इति अधिकारः आगच्छति। कः अर्थः? दूरात् हूते, हूतिः ह्वेञ् इति धातुः अस्ति, तस्य आह्वानम् इति वयं वदामः। सो हूतिः नाम आह्वानं, टु काल् औट्। कुतः? समीपे एव कश्चित् अस्ति चेत् अस्माभिः प्लुतस्य प्रयोगः कर्तव्यः नास्ति। दूरात् हूते, दूरे कश्चित् अस्ति, तस्य आह्वानं क्रियते। सः अत्र न पश्यति, तस्य अभिमुखीकरणं यदा अस्माभिः कर्तव्यं तदा किं भवति? वाक्यस्य टेः प्लुतः भवति। वाक्यं वयं प्रयुञ्ज्महे, यथा कृष्णः तत्र दूरे कुत्रापि अस्ति, एहि कृष्णा इति वयम् आह्वयामः चेत् वाक्यस्य सम्बोधनं कर्तुं यस्य वाक्यस्य प्रयोगं कुर्मः तस्य टेः टि संज्ञा अस्माभिः पूर्वं दृष्टा। शकन्ध्वादिषु पररूपं वाच्यम् इत्यत्र अचोन्त्यादि टि इति सूत्रमासीत्।
टि इत्युक्ते अन्तिमः स्वरः ततः व्यञ्जनानि इति तस्य टेः वाक्यस्य अन्ते यः टी भागः अस्ति अर्थात् टी भागे यः स्वरः अज्वर्णः अस्ति तस्य प्लुतः भवति स च प्लुतः उदात्तः भवति उदात्तस्वरः तस्य भवति इति अस्य सूत्रस्य अर्थः दूरात् संबोधने वाक्यस्य टेः प्लुतः वा विकल्पेन भवति सक्तून् पिब देवदत्ता इति उदाहरणं कश्चित् देवदत्तः दूरे कुत्रापि अस्ति तस्य संबोधनं कर्तव्यं माता आह्वयति किमर्थम् आह्वयति सक्तून् पिब सक्तु इति पदार्थ विशेषः इट इज समथिंग लाइक कंजी और porridge ओके सक्तून् इति तत् पातुं यदा दूरात् आह्वयति सः कुत्रापि दूरे कार्यरतः अस्ति तदा वाक्यस्य टी भागः तत्र देवदत्त इत्यत्र अन्तिमः आकारः तस्य प्लुतः भवति सक्तून् पिब देवदत्ता इति अन्ते प्लुतस्वरः भवति एवमेव यदि एह्येहि राजवर्मान् कस्यचित् नाम राजवर्मन् इत्यस्ति चेत् तत्र अन् इति टी भागः तत्र अकारस्य प्लुतः भवति आ इति प्लुतस्वरः भवति एवञ्च दूराद्धूते च इत्यनेन किमुच्यते दूरात् संबोधने वाक्यस्य अन्ते यः अज्वर्णः तस्य प्लुतः भवति इत्युच्यते प्लुत विधायकम् वस्तुतः इदं संज्ञासूत्रं न क्षन्तव्याहं मया न दृष्टमिदं this is not a samnya sutra because it is converting a hrasva swara or a dirgha swara depending on whichever it is. So it is pluta vidhanam anena kriyate kripaya asya parivartanam kurvantu. I don't know why I did not notice that. This is a vidhi sutra which is giving a pluta for a hrasva or a dirgha. hrasvasya sthane अथवा दीर्घस्य स्थाने प्लुतस्य विधानमेव क्रियते न तु प्लुत संज्ञा प्लुत संज्ञा सूत्रं तु उकालोज् ह्रस्व दीर्घ प्लुतः इत्येव Was there a problem in between audio or video? मया अधुनैव दृष्टं बहुभिः उच्यते रमा भगिनी It was fine, right? Sarvam Shrutam. अस्तु तर्हि केषाञ्चित् पक्षे समस्या आसीत् इति मन्ये यदि मध्ये किमपि न श्रुतं कृपया मुद्रणं दृष्ट्वा पठन्तु सरलमेव सूत्रं दूराद्धूते च इति सूत्रेण प्लुत विधानं क्रियते यत्र दूरात् संबोधनं क्रियते कस्यचित् संबोधनं क्रियते तत्र वाक्यस्य टेः प्लुतः विकल्पेन भवति इति सूत्रस्य अर्थः अत्र अस्माकम् इत्युक्ते प्लुतः अस्ति इत्येव ज्ञातम् इदानीं प्लुत संज्ञाम् आश्रित्य तत्र अन्यत् किमपि कार्यं क्रियते प्लुत प्रगृह्य अचि नित्यम् इति षष्ठाध्यायस्य प्रथमपादे इदं सूत्रमस्ति इदं प्रकृतिभाव विधायकं सूत्रम् एते अचिपरे प्रकृत्या स्युः इति सूत्रार्थः तत्र संहितायाम् इत्यधिकारः गतवर्गेऽपि दृष्टं प्रकृत्यान्तः पादमव्यपरे इत्यतः प्रकृत्या इति अनुवर्तते प्रकृतिभावः अनेन विधीयते प्लुत प्रगृह्याः अचि प्रकृत्या भवन्ति नित्यम् इत्युच्यते इतः पूर्वं यथा अस्माभिः दृष्टं सर्वत्र विभाषागोः अमङ्स्फोटायनस्य इत्यादिषु विकल्पेन प्रकृतिभाव विधानं
आदेशविधानम् आसीत् अत्र तु विशिष्य नित्यम् इति उक्तत्वात् नित्यं प्रकृतिभावः भवति तर्हि सन्धिः न करणीयः इत्येव अर्थः प्लुतप्रगृह्याः अचि नित्यं प्रकृत्या इति अनुवर्तते संहितायामपि संहितायां सत्यामपि सन्धिः न भवति प्रकृतिभावः एव भवति संहिताभावे सन्धिः न भवति इति भिन्नं तस्य अस्य सम्बन्धः नास्ति संहितायां विवक्षितायाम् अपि सन्धिः न भवति इत्येव प्रकृतिभावः प्लुतप्रगृह्याः प्रथमा बहुवचनम् अचि प्रकृत्या भवन्ति प्रकृतिरूपेणैव तिष्ठन्ति परिवर्तनं न प्राप्नुवन्ति कदा अचिपरे अत एव अचिपरे ये ये सन्धयः भवन्ति तेषु एव प्रकृतिभावः भवति नित्यं कंपल्सरिली इत्यर्थः अत्र प्लुतसंज्ञकाः वर्णाः इदानीमेव दृष्टाः प्लुतस्य अचिपरे उदाहरणम् अस्ति आगच्छ कृष्णा अत्र गौश्चरति अत्र वाक्यद्वयम् अस्ति संबोधनस्य किं वाक्यमस्ति आगच्छ कृष्णा इति तत्र दूराद्धूते च इत्यनेन कृष्णा इत्यत्र णकारात् परः अकारः प्लुतः भवति प्लुतविधानम् अस्ति दूराद्धूते च इत्यनेन इदानीम् अग्रे यदा अत्र गौश्चरति कृष्णः कुत्रापि गाम् अन्विष्यन् दूरे अस्ति तस्य मित्रं अत्र पश्यति गौः अत्र अस्ति तर्हि अत्र आगच्छ इति आह्वयति तत्र संबोधनस्य वाक्यमस्ति आगच्छ कृष्णा इति अत्र गौश्चरति इति अपरं वाक्यमस्ति तत्र वाक्यस्य टेः इत्यनेन कृष्णा इत्यत्र अकारस्य प्लुतः कृतः अत्र इति अग्रे यदा अज्वर्णः अस्ति तदा अकस्सवर्णे दीर्घः प्लुतः अपि अक् एव तत्र सवर्णे दीर्घस्य प्रसङ्गः अस्ति किन्तु प्लुतः अचिपरे नित्यं प्रकृत्या भवति अन्यथा प्लुतस्य श्रवणमेव न भवति यतोहि यदि सन्धिः क्रियते तर्हि तत्र दीर्घः एव आदेशः स्यात् अतः प्लुतः अचि नित्यं प्रकृत्या भवति इत्यनेन प्रकृतिभावः भवति प्रकृतिभावः एव नित्यः प्लुतः नित्यः न सो यदि प्लुतः न क्रियते दूराद्धूते च इति प्लुतः विकल्पेन भवति यदि प्लुतः न क्रियते तर्हि आगच्छ कृष्णात्र गौश्चरति इति साधुरेव प्लुतः क्रियते चेत् ततः सन्धिः कर्तुं न शक्यते प्लुतस्य नित्यं प्रकृतिभावः भवति अनेन सूत्रेण विल् प्लुता कम् इन् श्लोकास् श्लोकेषु प्रायः प्लुतस्य प्रयोगः न क्रियते प्लुतः वैकल्पिकः इति उक्तत्वात् प्लुतस्य प्रयोगः कर्तव्यः इति नास्ति यदि तत्र मध्ये प्लुतस्य योजनं क्रियते छन्दोभङ्गः भवति यतोहि तत्र मात्रा अथवा कालगणना अपेक्ष्यते अतः सामान्यतः श्लोकेषु प्लुतस्य प्रयोगं न कुर्मः वेदमन्त्रेषु तु प्लुतः बहुधा मध्ये मध्ये अपि भवति टेः इत्यनेन अत्र अत एव मया आदौ अपि दृष्टं वाक्यद्वयमस्ति संस्कृते वाक्यस्य मध्ये संहिताभङ्गः भवेत् इति नियमः नास्ति ओके सो एक्चुअली किं नाम वाक्यं संस्कृते विशिष्य व्याकरणशास्त्रानुगुणं किं वाक्यम् इति चेत् एकतिङ् वाक्यम् एकं क्रियापदं विशिष्य तिङन्तं भवेत् तेन सह यद्यत् सम्बध्यते क्रिया कारकान्विता क्रिया वाक्यं क्रियापदं भवति तस्य कारकाणि भवन्ति तद् आहत्य एकं वाक्यं भवति आगच्छ कृष्ण आगच्छ इति तिङन्तम् अत एव अत्र वाक्यरूपेण दत्तम् आगच्छ इति
क्रियापदमस्ति तेन सम्बद्धं कृष्ण इत्येव। अत्र गौः चरति इति एतेषां पदानाम् अनया क्रियया सह सम्बन्धः नास्ति। अतः आगच्छ कृष्ण इति एकं वाक्यम्। अत्र गौः चरति इति द्वितीयं वाक्यम्। अत्र चरति इति क्रियापदमस्ति, तस्य कर्त्री गौः अधिकरणम् अत्र। सो दिस् अत्र गौश्चरति इति एकं वाक्यम्, पुनः आगच्छ कृष्ण इति अपरं वाक्यम्। द्वयोः वाक्ययोः मध्ये संहिता न भवेत् इति कोऽपि नियमः नास्ति। संस्कृते तत्र वाक्यस्य अन्ते फुल् स्टाप् दातव्यमेव इति नास्ति। यथा वयं श्लोकान् पश्यामः, इदानीं बहु प्रसिद्धः कश्चित् श्लोकः अस्ति। रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमू रामाय तस्मै नमः। कुत्र वयं तत्र विरामं दद्मः? यत्र श्लोके यतिः अस्ति तत्रैव वयं विरामं दद्मः, न तु वाक्ये। तत्र प्रथमपङ्क्तौ एव रामो राजमणिः सदा विजयते इति एकं वाक्यं, रामं रमेशं भजे इति द्वितीयं वाक्यं। वाक्यं भिन्नमस्ति। वाक्ये संहिताभङ्गः भवेत् इति किमपि नास्ति नियमः संस्कृते। वाक्यद्वयं संहितायां भवितुम् अर्हति। अत्र वाक्यद्वयमस्ति। प्रथमस्य वाक्यस्य अन्ते कृष्ण इत्यस्ति, तत्र ति भागः अस्ति, सः अकारः, अतः तस्य प्लुतः भवति इति ज्ञातव्यम्। तस्य प्लुतस्य अग्रे अज्वर्णे परे सन्धिः न भवति, प्रकृतिभावः भवति। अयमेव प्रश्नः भिन्नैः क्रमैः बहुभिः पृष्टः। Can sentence have multiple kriyapadas? If there are multiple tingantas, they are multiple sentences, except in very few rare cases. प्रगृह्यस्य अर्थः कः? अग्रे वयं जानीमः प्रगृह्यस्य अर्थं। वयम् अग्रिमखण्डे अस्माभिः प्रगृह्यसंज्ञा अधीयते। एतावता तु प्लुतसंज्ञा एव अधीता। अपरः प्रश्नः, कृष्ण आगच्छ इति वयं वदामः चेत् तत्र प्लुतः कस्य भवति, भवति वा इति तत्र मतभेदः अस्ति। केषाञ्चित् मते यत्र तस्य नामधेयं यम् आह्वयामः तत् पदम् अन्ते यदा अस्ति तत्रैव प्लुतः भवति इति क्वचिदस्ति। क्वचित् तु वाक्यस्य टेः इत्येव उच्यते। अतः वाक्यस्य तद्वाक्यं यदस्ति तस्य अन्ते भवति इत्यपि वदन्ति। Okay, so there are two a bit variant opinions on that. Okay. सामान्यानि उदाहरणानि यानि दीयन्ते तत्र नाम्नः एव अन्ते प्लुतः प्रदर्शितः अस्ति। Okay. अन्ये प्रायः न तथा सम्बद्धाः प्रश्नाः अत्र दृश्यन्ते। किमर्थम् एते प्रश्नाः आगताः इति मया नावगम्यते। When there are separate sutras for pluta varnas, why do we need to take 18 akaras in ach? See, I mean, they are that akarasya ashtadasha prabhedaah santi. Katham santi, tatra kim kim asti, hrasvaha asti, dirghaha asti, plutaha asti, ityeva tatra uktam. Tatra tasya asya sambandhaha nasti. Ityukte प्लुतविधायकैः सूत्रैः किमुच्यते? कुत्र प्लुतवर्णस्य प्रयोगः भवति इत्येव उच्यते। तत्र अस्माभिः किमधीतं? सामान्यतः वर्णानाम् एतावन्तः प्रभेदाः भवन्ति इति अधीतं। परस्परसम्बन्धः तथा नास्ति इति भाति। एवमेव अदेङ्गुणः इत्यत्र तपरकरणं किमर्थं? प्लुतस्य तु संहिता नास्ति इति अस्माभिः नोक्तम्। अत्र किमुच्यते? प्लुतस्य अचिपरे सन्धिः न भवति इत्येतावदेव अस्माभिः उच्यते।
प्लुतस्य गुणसंज्ञा न भवेद् इत्येतदर्थं तत्र अदेङ्गुणः इत्यत्र तपरकरणम्। गुणः तत्र आदेशः, तत्र इत्युक्ते गुणसंज्ञा प्लुतस्य न भवति इत्येव तत्र तपरकरणेन उच्यते। तस्य संहिता अस्ति वा न वा अथवा प्रकृतिभावस्य गुणसंज्ञायाः च न कश्चित् सम्बन्धः। अग्रे गच्छामः। नित्यं मीन्स् कंपल्सरी, यस्। प्रकृतिभावः नित्यः। सो प्लुतस्वरः अस्ति चेत् तत्र अग्रे अज्वर्णः अस्ति चेत् प्लुतस्य अचिपरे सन्धिः न भवति इति अनेन सूत्रेण उच्यते। Is this an apavada to akasavarne dirghah? It is an apavada to all swara sandhis. Whatever possible sandhi you have, it depends on which is the swara next to. It could be an apavada to savarna dirgha, to vriddhi, to guna. अग्रे यः वर्णः अस्ति, पूर्वं यः वर्णः अस्ति, तमाश्रित्य कः सन्धिः इति सर्वेषाम् अच्सन्धीनाम् अयम् अपवादः, नित्यं प्रकृतिभावः भवति इति। अत्र अस्य गृहकार्यं दूरात् सम्बोधनवाक्येषु यथा योग्यं प्लुतं लिखत। टेः इत्युक्ते कस्य प्लुतः भवति इति अत्यन्तं सरलः एव अभ्यासः। अन्तिमस्वरस्य प्लुतवर्णः करणीयः दूराद्धूते च इत्यनेन। द्वितीयः प्रश्नः, प्लुतप्रकृतिभावं ससूत्रं सोदाहरणं निरूपयत। प्लुतः नाम कः, प्लुतस्य प्रकृतिभावः केन सूत्रेण भवति इति सोदाहरणं वक्तव्यम्।